एकं गुरुकुलमस्ति। गुरुकुले एकः गुरुः शास्त्राणि पाठयति। तस्याः 7 शिष्याः सन्ति। एकदा गुरुः छात्रान् आह्वयति, वदति च, आगच्छन्तु आगच्छन्तु प्रियतमाः शिष्याः, भवन्तः सर्वे मम गुरुकुले सम्यक् पठितवन्तः। अद्य गुरुकुलस्य वार्षिकोत्सवः अस्ति। अहं सर्वेषां कृते एकम् उपायनं ददामि, स्वीकुर्वन्तु। धन्यवादः गुरो, वयं सर्वे कृतवन्तः। पेटिकायां किम् अस्ति गुरो? शिष्ये, पेटिकायाम् अस्माकं धर्मस्य सर्वे ग्रन्थाः सन्ति। वेदाः, उपनिषदः, महाभारत, रामायणं, भगवद्गीता, भागवतम् इत्यादयः। किन्तु गुरु, पेटिका बन्धिता अस्ति, कुञ्चिका कुत्र अस्ति? वत्से, एषा पेटिका माया पेटिका, तालं विना बन्धिता अस्ति। तर्हि पेटिकायाः उद्घाटनं कथं कुर्मः? माया पेटिकाम् उद्घाटितुम् एकं गुप्तवाक्यम् आवश्यकम्। सङ्गणकस्य गुप्तवाक्यं जानन्ति खलु? तथा अस्ति माया पेटिकायाः गुप्तवाक्यम्। एतत् गुप्तवाक्यं भवतः समीपे अस्ति वा प्रभो? आम्, अस्ति, किन्तु अहं सम्पूर्णवाक्यं न ददामि। किमर्थं गुरु? एषा एव भवताम् अन्तिमा परीक्षा अस्ति। स्वीकृतानि पदानि उचितेन क्रमेण वदति चेत् माया पेटिकाम् उद्घाटिता भवति। कृपया अस्मभ्यम् एतानि पदानि ददातु प्रभु। आम्, आगच्छन्तु, अहम् एकं पदं ददामि, स्वीकरोतु। धन्यवादः गुरो। धन्यवादः गुरु। धन्यवादः गुरु। धन्यवादः गुरु। धन्यवादः गुरु। धन्यवादः गुरु। अस्तु, इदानीं भवन्तः सर्वे एकक्षणं यावत् स्वस्य स्वस्य पदं ध्यानं कुर्वन्तु। अस्तु, नेत्रे उन्मीलयन्तु। शिष्यो, नेत्रे उन्मीलयन्तु। चीटिकां किं लिखितम् इति पठन्तु। मम पदमस्ति कति? मम पदम् अस्ति कुत्र? मम पदम् अस्ति किम्? मम पदम् अस्ति कतः? मम चीटिकायां कुतः इति लिखितम्। मम चीटिकायां किमर्थम् इति लिखितम्। मम पदमस्ति कथम्। अस्तु, उत्तमम्। गुप्तवाक्ये एतानि 7 पदानि सन्ति। एकत्र उपविश्य स्वस्य स्वस्य पदं 5 वारं भक्त्या जपं कुर्वन्तु। तदा गुप्तवाक्यस्य ज्ञानोदयं भवति। अस्तु, तथास्तु। किं ओहो, आश्चर्यम्! माया पेटिका स्वयमेव उद्घाटिता जाता। माया पेटिकायां स्थितान् ग्रन्थान् शिष्याः स्वीकुर्वन्ति, पठन्ति, आनन्दम् अनुभवन्ति च। सम्यक्। संस्कृतेन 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 भाषणं कुरु, सम्भाषणं कुरु।
भाषणं कुरु सम्भाषणं कुरु सरल च मधुर च सरल च मधुर च सुन्दरी च एषा भाषा सुन्दरी च एषा भाषा आगच्छन्तु आगच्छन्तु आस्वादयन्तु आगच्छन्तु आगच्छन्तु आस्वादयन्तु ओ दित्तितारा दित्तिते दित्ते तैतैतैतु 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 जयतु संस्कृतं जयतु संस्कृतं वदतु संस्कृतं वदतु संस्कृतं लसतु संस्कृतं लसतु संस्कृतं Sanskrit Bharati has been spreading the joy of speaking and understanding Sanskritam all over the world, including the USA. Charlotte Sanskrit Kendra has been doing that seva since 2008. All over Shastras, Vedas, Puranas, Mahabharatam, Ramayana, Bhagavad Gita, Yoga and Ayurveda texts are all in Sanskritam. If we learn Sanskritam as a language and are able to speak it, we can study and understand this text without losing their meaning in translation. In today's Rupakam, you saw that using 7 question words, Sapta Kakaraha, the students are able to explore the world in Sanskritam. Please join our Kendram classes for children and adults to learn how easy it is to start speaking in Sanskritam. You will be amazed at how easy and effective the Sanskrit Bharati method of teaching Sanskritam is to the student of any age, irrespective of their knowledge. Thank you. Dhanyawad.